श्री नरसिंह का वचन वक्षे प्रलादेनोदितं नोदित पुरा सर्वरक्षाकर पुण्य सर्व उपद्रवनाशन सर्वसंपत्कर्गमोक्ष प्रदायक ज्ञावा नृसिंह देशम हेम सिंहासन लक्ष्मीयालङ्कितवामाङ्गं चतुर्भुजं कोमलाङ्गं स्वर्णगुण्डलशोपितं सरोजशोभितोरस्कं रत्नकीयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमुदिष्टा विराजितपदद्वन्द्व शङ्खचक्रादिहेतिभितासविनयं तूयमानमुदामितं सहृत्कमलसंवासं कृत्वा तु भवशे न श्रुं मे मे क्षिरं पातु लोपरत्नात्मसंभवः सर्वगोपीस्थम्भवासं पाद मे रक्षतु ध्वनि नृष्ं मे ॐ मे दृशो पातु सोमसूर्याविरोचनः स्मृतिं मे पातु नरहरीमुनिर्वर्यास्तुतिप्रिया नाशं मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रिया सर्वविद्याधिपक्पातु नस्मिन्मोरसनं वक्त्रं पातु इन्दुवदना सदा प्रह्लादवर्तितः नृसिंह पातु मे कण्ठं सन्धौ भूभरणान्तकृ दिव्यात्रशोभितौ भुजो नृसिंह पातु मे भुजौ करो न सिंह पाँ सर्वत योगी सा निवास पाँ मे हरी मध्यम पाँ हिण्यािविदिदारणा नाभ मे पा नरहरी स्वनाब्रह्म संस्कृता ब्रह्मांडकोट कट्याशु पा कटि उच्चं मे पातु भुक्त्यानां मन्त्राणां भूज्यरूपदृ पूरुमनोभव पातु जानुनी नररूपदृशे पातु धरावाराहर्तायुसो नरकेसरी सुरराजप्रतः पातु पादो मे नरहरीश्वरः सहर्षशीर्षपुरुषा पातु मे सर्वशस्तनु महोग्रपूरतः पातु महावीराग्नजोग्तः महाविष्णु दक्षिणे तु महाज्वालस्तु नैरुतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतो मगः न पातु वायुम्यां सौम्यभीषणविग्रह ईशान्यं पातु भद्रो मे सर्वमङ्गलदायका संसारभयत्पातु मृत्युमृत्यो नरकेसरी इदं नरसिंहकवचं प्रह्लादमुखमण्डितम् भक्तिमान्यं फटे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान्धनवान्दोके दीर्घायुषु उपजायते यं यं कामयते कामं तं तं प्राप्नोति असंशयं सर्वत्र जयमाप्नोति सर्वत्र विधिः भवे भूमि अन्तरिक्षदिव्यानां ग्रहणां विनिवारणं वृश्चिको रगसम्भूतांशापर्हणपरम् ब्रह्मराक्षसयक्षाणां दूरोच्चारणकारणं भूदेवा तालपत्रे वा कवचं विहितं शुभं करमूलाद्कमीनासिद्धये कर्मसिद्धया देवासुरमनुष्येषु संशप्पचयं लभे एकसंज्ञं वायः पटे नियतो नरः सर्वमङ्गलमाङ्गल्यं मुक्तिमुक्तिं जगति गात्रं च सहस्राणि पटे शुद्धात्मनं दृढं कवचस्यास्य मन्त्रस्य मन्त्रशिक्तिप्रजायते अनेन मन्त्रराजेना कृत्वा भक्ष्मभिमन्त्रणं तिलकं विम्यशेतस्तु तस्य ग्रहभयं हरे तिवारं जपमानस्तु दत्तवार्याभिमन्त्र च प्राशयेद्यो नरो मन्त्रं नरसिंह तस्य रोगा प्रणश्यन्ती च श्रुक्षिसम्भवः किमत्र बहु नरसिंहसदृशो भवे मनसा चिन्तितं यस्तु स तत् प्राप्नोति संशयं भर्जयन्तं भर्जयन्तं स्फोटयन्तं हरन्तम् रूपयन्तं तापयन्तं दिव्यजं क्षेपयन्तं क्षिपन्तं क्रन्दयन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं हरन्तं विजयन्तं पूर्णयन्तं शरनिकरशतदिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं नि श्रीनरसिंहकवचं सम्पूर्णम्